यः शम्भुतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषम् तमहं भजामि। दीपार्चिरेव हि दशान्तरमभ्युपेत्य दीपायते विवृतहेतुसमानधर्म यस्तादृगेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषम् तमहं भजामि। यः कारणान्नवजले भजति स्म योग निद्रामनन्तजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परां स्वमूर्तिम् गोविन्दमादिपुरुषम् तमहं भजामि। यस्यैकनिःश्वसितकालमतावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथाः विष्णुर्महांस इह यस्य कलाविशेषो गोविन्दमादिपुरुषम् तमहं भजामि।